श्रीरामकृष्णमङ्गलाशासनं। मङ्गलं देशिकेन्द्राय यमीनां चक्रवर्तिने पराशक्तिस्वरूपिण्यै देव्यै मात्रे च मङ्गलम्। सत्यसन्धस्य भक्तस्य शुधीनामस्य शूनवे गदाधराय मेदिन्याम् अवतीर्णाय मङ्गलम्। गदाधरसुधाम्ने च भक्त्या वेष्टितचेतसे अनाद्वदन्त्यवृन्दाय मङ्गलं ब्रह्मचारिणे। भवधारणदक्षायां सन्निधौ दक्षिणेश्वरे अपूर्वकालिका पूजा निरदायास्तु मङ्गलम्। मधुरानादविश्वास सेवा निर्वृत्य चेतसे तपश्चरणशीलाय योगीशायास्तु मङ्गलम्। साधकव्या च सन्तृष्ट सर्वात्मनाय सुवर्त्मने सर्वतन्त्रस्वतन्त्राय नित्यसिद्धाय मङ्गलम्। तपसी ब्रह्मचर्यै च यासस्वसहधर्मिणी तस्या श्रीशारदा देव्या भर्ते भवतु मङ्गलम्। तोतापुरीयति प्राप्त चरमाश्रमहेतुके समाधौ निर्विकल्पाख्ये सुदीर्घस्ताय मङ्गलम्। स्थिताय मातुरादेशा जगदुद्धारकारणात् पूर्णाहन्तास्थितौ भाव मुखे भवतु मङ्गलम्। पश्यते मातरं श्रीषु मृत्पिण्डं काञ्चनं तथा सर्वभूतेषु च ब्रह्म मायातीताय मङ्गलम्। सदारोऽपि विरक्तानां यतीनां पुरतस्तु यः सदा शिवस्वरूपाय तस्मै भवतु मङ्गलम्। ब्रह्मानन्दादिचक्षिष्य गणभूताय पदे श्रुतीत्तानाय बोधाय परमहंसाय मङ्गलम्। गर्जद्वेदान्तसिंहेन विवेकानन्दरूपिणाम् अपास्त्यनिद्रापूर्णेय कारितायास्मै च मङ्गलम्। संसारसागरेन्द्राय सेतुभूताङ्गिरेणवे गुरवे सर्वलोकानां रामकृष्णाय मङ्गलम्। ॐ स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय मङ्गलम्। मङ्गलं गुरुदेवाय देव्यै मात्रे च मङ्गलम्। मङ्गलं भक्तवृन्देभ्य सर्वलोकाय मङ्गलम्। मङ्गलं भक्तवृन्देभ्य सर्वलोकाय मङ्गलम्।